ॐ श्रीगणेशाय नमः। ॐ अथ श्री भौमस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः। लोहितो लोहिताङ्गश्च सामगायी कृपाकरः। धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। भूतिदो ग्रहपूज्यश्च वक्रो रक्तवपुः प्रभुः। एतानि कुजनामानि यो नित्यं प्रयतः पठेत्। ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम्। रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हरि सर्वदा। ऋणरेखः प्रकर्तव्या दग्धाङ्गारस्तदग्रतः। 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चात् वामपादेन सस्पृशन्। एवं कृत्वा न सन्देहः ऋणहीनो धनी भवेत्। भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति। येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती। स्त्रवश्च हता येन भौमेन महितात्मना। सप्रियतां तु भौमोऽद्य तुष्टो भूयात् सदा मम। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः। लोहितो लोहिताङ्गश्च सामगायी कृपाकरः। धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। भूतिदो ग्रहपूज्यश्च वक्रो रक्तवपुः प्रभुः। एतानि कुजनामानि यो नित्यं प्रयतः पठेत्। ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम्। रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हरि सर्वदा। ऋणरेखः प्रकर्तव्या दग्धाङ्गारस्तदग्रतः। 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चात् वामपादेन सस्पृशन्। एवं कृत्वा न सन्देहः ऋणहीनो धनी भवेत्। भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति। येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती। स्त्रवश्च हता येन भौमेन महितात्मना। सप्रियतां तु भौमोऽद्य तुष्टो भूयात् सदा मम। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मावबोधकः। लोहितो लोहिताङ्गश्च सामगायी कृपाकरः। धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। भूतिदो ग्रहपूज्यश्च वक्रो रक्तवपुः प्रभुः। एतानि कुजनामानि यो नित्यं प्रयतः पठेत्। ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम्। रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हरि सर्वदा। रणरेखाः प्रकर्तव्या दग्धाङ्गारस्तदग्रतः। 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चात् वामपादेन सस्पृशन्। एवं कृत्वा न सन्देहः ऋणहीनो धनी भवेत्। भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति। येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती। स्त्रवश्च हता येन भौमेन महितात्मना। सप्रियतां तु भौमोऽद्य तुष्टो भूयात् सदा मम।